दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तै शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यमुमाधगं देववरं नमामि। नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान ईक्षार्थमक्षित्रितयं यैष। पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि शम्भुं पुरुषं पुराण नमामि सर्णं त्वमपारवाम नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं।